नमस्कारः। मम नाम पूजाश्री। अहं तृतीयकक्षायां पठामि। अहं जमल्पालमध्ये वसामि। रविवासरः सोमवासरः मंगलवासरः बुधवासरः गुरुवासरः शुक्रवासरः शनिवासरः। अद्य कः वासरः? अद्य गुरुवासरः। श्वः कः वासरः? श्वः शुक्रवासरः। परश्वः कः वासरः? परश्वः शनिवासरः। अद्य कः वासरः? अद्य गुरुवासरः। ह्यः कः वासरः? ह्यः बुधवासरः। परह्यः कः वासरः? परह्यः मंगलवासरः। बहु उत्तमम्। धन्यवादः। बहु